आदिवराहीस्तोत्रम्। नमोऽस्तु देवी वाराही जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवती प्रिये। जयक्रोडास्तु वाराही देवी त्वं च नमाम्यहम्। जय वाराही विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्दिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोस्तम्भकरी वन्दे त्वां जिह्वास्तम्भकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरु ते योऽग्नौ वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फट्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाध्याननास्तोत्रं सर्वपापविनाशनं पठेद्य सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्यवः। महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। इति श्री आदिवराही स्तोत्रं सम्पूर्णम्।